श्रीमन्नारायणीयं दशकं 11। क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विविक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तान् अभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथौ अथ पार्श्वदौ तौ सम्भ्रमयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात कृपं न्यगादीः त्वदीयवृत्यावत काश्यपातौ सुरारिवीरौ उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवाद्यौ हिरण्यपूर्वकशिपुकिलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषान्यरुन्धां निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रो रणाय धावन् अनवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्दिरोगान् मरुदालयेश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।